देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्यसे महि देवहितं जदायुः शतमिन्दु शरदो वन्ति देवा जत्रांशकराजरसन्तनूर्नाम्नः पुत्रासो जत्रपितरो भवन्ति मानो मध्यारीरिखतादिशन्तौ ॐ स्वस्त्यस्मिता विनाशाख्या धर्मकल्यां निवृत्तिता विनायकप्रिया नित्यं तां च स्वस्तिं कुर्वन्तु नः नारदाद्या ऋषिगणा ये चान्ये च तपोधनाः भवन्तु यजमानस्य आशीर्वादपरायणाः भूर्भुवः स्वः भूर्भुवः स्वः तत्रादो हाथ जोड़े सर्वप्रथम विघ्न विनायक भगवान गजानन गणपति महाराज ना चरणों में वंदन करिए। ओम श्रीमन्महागणाधिपतये नमः। ત્યારબાદ આપના ઈષ્ટ દેવતાઓને નમસ્કાર કરવાની ભાવના ઓમ ઈષ્ટ દેવતાભ્યો નમઃ। ત્યારબાદ આપના કુલના દેવી દેવતાઓને કુળદેવી માતાજીને વંદન કરવાના શ્રી કુલદેવતાભ્યો નમઃ। આ સ્થાન પર વિરાજમાન भगवान रामचंद्र जी सहित तमाम देवी देवताओं ने नमस्कार करवाना श्री स्थान देवताभ्यो नमः। अपना गाम ની અંદર આવેલા તમામ દેવી દેવતાઓને નમસ્કાર કરવાના ગ્રામ દેવતાભ્યો નમઃ। ભગવાન બ્રહ્માજી અને સાવિત્રીજીને નમસ્કાર કરજો। ઓમ વાણી હિરણ્યગર્ભાભ્યામ નમઃ। ભગવાન ઇન્દ્ર ઇન્દ્રાણીને નમસ્કાર કરજો। ઓમ સતી પુરંદરાભ્યામ નમઃ। भगवान लक्ष्मी नारायण ने नमस्कार करजो। ओम लक्ष्मी नारायणाभ्याम नमः। भगवान शिव पार्वती ने नमस्कार करजो। ओम उमा महेश्वराभ्याम नमः। आपना माता पिता ने गुरुना चरणों में वंदन करजो। माता पिता गुरु चरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। आ कर्मणा प्रधान देवता माता तुलसी जी भगवान नारायण पिता कृष्ण परमात्मा ना चरणों में वंदन करजो। एतथा कर्म प्रधान देवताये भगवते वृंदाये नमः। भगवते महाकृष्णाय नमो नमः। अस्तु पुण्यं पुण्याः दीर्घमायुरस्तु इति भवन्तो ब्रुवन्तो अस्तु तेनायु प्रमाणेन पुण्यं पुण्याः दीर्घमायुः। બે હાથ જોડે ભગવાન ગણેશજીના 12 નામોની સ્તુતિ વડે ભગવાન ગણેશજીના ચરણોમાં નમસ્કાર। શુંખસ્તૈકદંતસ્ત કપિલો ગજકર્ણકલંબોદરશ્ચ વિકટો વિઘ્નનાશો વિનાયક ધૂમ્રકેતુર્ગણાધ્યક્ષો બાલચંદ્રો ગજાનન द्वादशैतानि नामानि यपते शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नावदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यत्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये